श्रीलक्ष्मीगद्यं श्रीवेङ्कटेशमहिषी श्रितकल्पवल्ली पद्मावती विजयतामिह पद्महस्ता श्रीवेङ्कटाख्यधरणी भृदुपत्यकायां या श्रीशुकस्य नगरे कमलाकरे भूत् भगवती जय जय पद्मावती हे भागवतनिकर बहुतर भयकर बहुलोद्यमयमसद्मायति हे भविजयभवयनाशि भाग्यपयोराशि वेलातिगलोलविपुलतरोल्लोलविचलीलावहे पद्मजभवयुवती प्रमुखामरयुवती परिचारकयुवती वितती सरति सततविरचितपरिचरणचरणाम्भोरुहे अकुण्ठवैकुण्ठमहाविभूतिनायकी अखिलाण्डकोटिब्रह्माण्डनायकी श्रीवेङ्कटनायकी श्रीमती पद्मावती जय विजयी भव क्षीराम्भोराशिसारै प्रभवति रुचिरैर्यस्वरूपे प्रदीपे शेषाण्येषां रुजीषाण्यजनिषतः सुधाकल्पदेवाङ्गनाद्याः यस्या सिंहासनस्य प्रविलसति सदा तोरणं वैजयन्ती सेयं श्रीवेङ्कटाद्रिप्रभुवरमहिषी भातु पद्मावती श्री जय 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 कमलापति, करभोदन, सुस्मित, जगदीश्वरकमलापतिकरुणारसवरुणालयवेले चरणाम्बुजशरणागतकरुणारसवरुणालयमुरभादनकरबोधन सफलीकृतशरणागतजनतागमवेले किञ्चिदुदञ्चितसुस्मितभञ्जितचन्द्रकलामदसूचितसम्पद विमलविलोचनचित कमलासन कमलासनसकृदवलोकन सज्जन दुर्जन भेदविलोपन लीलालोले शोभनशीले शुभगुणमाले सुन्दरभाले कुटिलनिरन्तरकुन्तलमाले मणिवरविरचितमञ्जुलमाले पद्मसुरभीगन्धमार्धवमकरन्दफलिताकृतिबन्दपद्मिनी बाले अकुण्ठवैकुण्ठमहाविभूतिनायकी अखिलाण्डकोटिब्रह्माण्डनायकी श्रीवेङ्कटनायकी श्रीमती पद्मावती जय विजयी भव श्रीशैलानन्तसुरेत्सधवमुपवने <empezar> चोरलीलाञ्चरन्ती चाम्पेये तेन बद्धास्वपतिमवरयत्तस्य कन्या सतीया यस्याः श्रीशैलपूर्णश्वशुरति च हरेस्तातभावं प्रपन्नः सेयं श्रीवेङ्कटाद्रिप्रभुवरमहिषी भातु पद्मावती श्री खर्वी भवदति गर्वीकृतगुरुमेर्वीशगिरीमुखोर्वीधरकुलधर्वीकरदयितोर्वीधरशिखरोर्वी पणिपतिगुर्वीश्वरकृतरामानुजमुनि नामाङ्कितबहुभूमाश्रय सुरधामालय वरनन्दनवन सुन्दरतारानन्दमन्दिरानन्त गुरुवनानन्त केळीयुतनिभृततरविहृतिरतलीलाचोर राजकुमारा निजपति स्वैरसविहविहार समयनिभृतोषितपणिपति गुरुभक्तिपाशवंशवद निगृहीतारामचम्पकनिबद्धे गुरु भक्तजनावनभद्रश्रद्धे भजनविमुख भविजन संतत सन्नद्धे। भागधेयगुरुभव्यशेषगुरुबाहुमूलधृतबालिका हूते श्रीवेङ्कटनाथवरपरिगृहीते श्रीवेङ्कटनाथ तातभूतश्रीशैलपूर्णगुरुगृहस्नूषा भूते अकुण्ठवैकुण्ठमहाविभूतिनायकी अखिलाण्डकोटिब्रह्माण्डनायकी श्रीवेङ्कटनायकी श्रीमती पद्मावती जय विजयी भव श्रीशैले केलिकाले मुनिसमुपगमे या भयात् प्राक् प्रयाता तस्यै तदनुशुकपुरे पद्मकासारमध्ये प्रादुर्भूतारविन्दे विकचदलचये प्रत्युरुग्रे स्थपोभिः सेयं श्रीवेङ्कटाद्रिप्रभुवरमहिषी भातु पद्मावती श्री भद्रे भक्तजनावननिर्निद्रे भववद्धक्षिण वक्षो लक्षणलाक्षालक्षित मृदुपदमुद्रे भञ्जितभव्यनव्यदर कोकनदमदविलसदधरोध्वविन्याससव्यापसव्यकर भय वितरण निपुणनिरूपणनिर्निद्रमुद्रेम् उल्लसधोर्धोतरापरकरशिखरयुगलशेखर निजमञ्जिमदभञ्जन कुशलवदन विधुमण्डल विलोकन विदीर्ण हृदयताविभ्रमधर विदलित विदलितदल कोमल युगल निरर्गल विनिर्गलत्कान्तिसमुद्रे श्रीवेङ्कटशिखर सह महिषी निकर कान्तलीलावसर सङ्गतमुनिकर समुदित बहुलतर बहुमान्ये श्रीशैलाधीशरचित दिनाधीशबिम्बरमाधीशविषय तपोजन्ये श्रीशैलासन्नशुकपुरीसम्पन्नपद्मसर उत्पन्नपद्मिनीकन्ये पद्मसरोवर्य रचितमहाश्चर्यघोरतपश्चर्य श्रीशुकमुनिर्धुर्यकामितवदान्ये मानवकर्मजालदुर्मलमर्मनिर्मूलनलब्धवर्ण दुर्मलमर्म निर्मूलन लब्धवर्ण निज सलिलजवर्ण वज्रस्फटिकसवर्ण सलिल सम्पूर्ण सुवर्णमुखरीसैकतसञ्जातसन्ततमकरन्द बिन्दुसन्दोहनिष्यन्द सन्दानितामन्दानन्दमिलिन्दवृन्द मधुरतरजङ्काररवररुचिरसन्ततसंफुल्लमल्लीमालति प्रमुखव्रतती वितति कुन्द कुरवकमरुवकदमनकादि गुल्मकुसुमहिमघमघमित घम तरुणिकरवीथीरमणीयविफुलतटोद्यानविहारिणी मञ्जुलतरमणिहारिणी महणीयतरमणिजिततरणिमु मकुटमनोहारिणी मन्थरतरसुन्दरगतिमत्तमराळयुवती सुगतीमदापहारिणी कलकण्ठयुवाकुण्ठकण्ठनादकलव्याहारिणी अकुण्ठवैकुण्ठमहाविभूतिनायकी अखिलाण्डकोटिब्रह्माण्डनायकी श्रीवेङ्कटनायकी श्रीमती पद्मावती जयविजयी भव यां लावण्यनदीं वदन्ति कवयः निधिं गच्छन्तीं स्ववंशगतांश्च तरसा जन्तोन्नयन्तीमपि यस्यामानननेत्रहस्तचरणान्द्यङ्गानि भूषारुचिरम्भोजान्यमलोज्ज्वलं च सलिलं सा भातु पद्मावती अम्भोरुहवासिनी अम्भोरुहासनप्रमुखा किल भूतानुशासिनी अनवरतात्मनाथवक्षः सिंहासनाध्यासिनी अङ्घ्रीयुगवतारपथसन्ततसङ्गाहमानघोरतरा भङ्गुरसंसारघर्मसन्तप्तमनुजसन्तापनाशिनी बहुलकुन्तलवदनमण्डलपाणिपल्लवरुचिरलोचन सुभगकन्धरा बाहुवल्लिका झगननितम्ब मण्डलमय वितत शैवालसंफुल्लकमलकुवलय कम्बुकमलिनी नालोत्तुङ्गविपुलपुलिनशोभिनी माधवमहार्णवगाहिनी महितलावण्यमहावाहिनी मुखचन्द्रसमुद्यतभालतलविराजमान विराजमान किञ्चिदुदञ्चितसूक्ष्माग्रकस्तूरीतिलकशूलसमुद्भूत भीतिविशीर्णसमुर्झितः सम्मुखभाग निकर मुदित ससीमन्तकुन्तलकान्ते स्फटिकमणिमयकन्दर्पदर्पणसन्देहसन्दोहि सकलजनसम्मोहि फलफलविमललावण्यललितसतमुदितमुदितमुखमण्डले महितं रदिममहिममन्दहासा सहिष्णु तदुदयसमुदितक्लमोदीर्णारुणवर्णविभ्रमद विडम्बितपरिणतबिम्बविद्रुमविलसदोष्ठयुगले परिहसितदर हसितकोकनदकुन्दरदमन् मन्थरतरोद्घत्वरविश्रुत्वर कान्तिवीचि कमनीया मन्द समुज्ज्वलतरमणिर्तर्जित तरणीताटङ्क कर्णशष्कूलीवलये बहिरुपगतस्फुरणाधिगतान्तरन्तरङ्गणभूषणगणवदन कोशसदन स्फटिकमणिमयभित्ति ताटङ्कुण्डलमण्डलनिघ निगा निगायमानविमलकपोलमण्डले निज भ्रुकुटिभटीभूतत्रक्षाष्टाक्षद्वादशाक्षसहस्राक्षप्रभृतिस्सर्वसुपर्वशोभनभ्रूमण्डले निठलपलकं मृगमदतिलकच्छलविलोककलोकविलोचन दोषविरचितविदलनवदन विदुमण्डलविगलितनासिकाप्रणालिका निगूढविस्तृतनासाग्रस्थूलमुक्ताफलच्छालाभिव्यक्तवदनबिलनिलीनकण्ठनालिकान्तः प्रवृत्तग्रीवामद्योच्चभागकृतविभागग्रीवागर्त विनिःसृतपृथुलविलसदुरोजशैलयुगल निर्झरझरीभूत गम्भीरनाभिह्रदावगाढा विलीन् दीर्घतरपृथुलसुधाधारा प्रवाहयुगलविभ्रमाधारविस्पष्टवीक्षमाण विशुद्धस्थूलमुक्ताफलमाला विद्योतितदिगन्तरे सकलाभरणकलाविलासकृत जङ्गमचिरस्थायि सौदामिनि शाकाङ्कुरे कनकरशनाङ्किङ्किणीकलनादिनि निजनतागुणनिजपतिनिकटनिवेदिनी निखिलजनामोदिनी निजपतिसम्मोदिनी मन्थरतरमेहि मन्दमिमम वेहि मयि मन आदेहि मम शुभमव मङ्गलमयि बाहि अकुण्ठवैकुण्ठमहाविभूतिनायकी अखिलाण्डकोटिब्रह्माण्डनायकी श्रीवेङ्कटनायकी श्रीमती पद्मावती जय जयविजयी भवा जियाच्छीवेङ्कटाद्रिप्रभुवरमहिषी नाम पद्मावती श्रीर्जियाच्छास्या कटाक्षामृतरसरसिकोवेङ्कटाद्रेरधीशः जीया श्रीवैष्णवाली हतकुमतकथावीक्षणैरेतदीयैर्जियाच्छ श्रीशुकर्षे पुरमनवत्तं सर्वसम्पत्समृद्धं श्रीरङ्गस्सूरिणेदं श्रीशैलानन्तसूरिवंशेन भक्त्या रचितं गद्यं लक्ष्मीः पद्मावती समादत्ताम् इति श्रीलक्ष्मीगद्यं सम्पूर्णम्